जगद्धात्री नमस्तुभ्यम् विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवा सृष्टिस्थित्यन्धकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु माम् नित्यम् सर्वावत्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् नमामि शिरसा देवीम् तुलसीम् विलसत्तनुम् याम् दृष्ट्वा पापिनो मर्त्य मुच्यन्ते सर्वकिल्पिषात् तुलस्या रक्षितम् सर्वम् दुजत्येतचराचरम् या विनिर्हन्ति पापानि दृष्ट्वा पापिभिर्नरैः नमस्तुलस्य पितराम् यस्यै दत्ता बलि खलौ कलयन्ति सुखम् सर्वम् स्त्रियो वस्यास्तथा परे तुलस्या नापरम् किञ्चित् दैवतम् जगतीतले।